সকলোলৈ শিৱৰাত্ৰিৰ শুভেচ্ছা জনালোঁ। এতিয়া শিৱৰাত্ৰি বুলি আমি ওলাইছোঁ ক'লে শিৱ মন্দিৰ ৰাতিপুৱা। এতিয়া অৱশ্যে দেৰিয়ে হ'ল, কেইটা বাজিলে? 10টা বাজিলেগৈ। তথাপি ওলাইছোঁ আমি এতিয়া ওচৰতে। যাবানে? ব'লা। জয় ভোলে বাবা। এইটো ভাতখন গৈ আছে সকলোলৈ, হয় নাই? এয়া পালোহি দেই। এতিয়া এইয়া দদা, এইটো এই দদা, এইটো নেলাগে প্ৰথমে এইফালে। কি কি আনিছে? বেলপাত আনিছে দে। বেলপাত আনিছো, গাখীৰ আনিছো, চব আছে। ফুল আনিছো। অ ওকে। এয়া পালোহি দেই। অঁ, কৰি ল বৌ, কৰি ল। ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले अस्मिन् सन्निधिं कुरु। ओम माधवाय नमः, राघवाय नमः, नारायणाय नमः, ऋषिकेशाय नमः। पुनः वैश्रव ध्रुवमसि वैश्रवमसि विष्णवे त्वा अग्निदेवता वातो देवता सूर्यो देवता चंद्रमा देवता वशो देवता रुद्रा देवता निजा देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्दैवतेन्द्रो देवता वरुणो देवतां देवौ शान्तिरन्तरिक्षं शान्तिः पृथिवीर्शान्तिरापः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिरेव शान्तिः श्यामा शान्तिरेदेः विश्वानि देव सवितदुरितानि पराशुव यद्धग्रं तन्नयाशुवः यतो यतः समीहते ततो नु धूम्रकेतुर्ग्राधैर्यो भालचन्द्रो गजाननः नामानि अभ्रेषणयादभिः विद्यारम्भे विवाहे च प्रवेशे सदा संग्रामे संत्रैकिवः विघ्नं ते न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। वक्रतुण्डं महाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपति स्मरामि। यावत्तेषां जयतेषां सुखतेषां प्राज्य येषां नन्दवृश्यामोद्यस्तनाथना यत्र योगेश्वरो कृष्णवेदपार्थो धनुर्धरा तत्र दिव्योर्भूते दुर्वानितिमतिमम गङ्गत्वे नमः। ध्यानम् आसनं। আমি যে বাবার নাম এটা দিব লাগিব, জেগাটো কি নাম বুলি কয়? মন্দিৰটো আমিতো শিৱ শিৱ থাকেই মানে কিবা এটা নাম দিব লাগিব। গম পাইছোঁ মানে নৰকদেশ্বৰ বুলি নাম, নৰকদেশ্বৰ তাত মানে যিটো মানে ৰাতিপুৱা যিটো চাকি ঠিক আছে। ইয়াত মানে এইফালে এইফালে अहमजाम विष्णुर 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 श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाय प्रवर्तमानस्य अद्य ब्रह्मयोर्य द्वितीयप्रहरादे श्रीश्वेतवाराहकल्पे देवस्य मन्वन्तरे अष्टामी सप्तमे दिवे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भूलोके भारतस्य भूखण्डे आर्यावृत्तदेशान्तर्गते असम प्रान्ते डिब्रूगढ़ मंडला अंतर्गत जामुपुरी पूरी कथा नामनी स्थाने वास्तव्य श्री निवारण कायिक वाचिक मानसिक सांसदिक सकल दोष स्थापन करणार्थे संकल्प अहम करिष्ये। नवग्रह अरुण देवता ভালে হ'ব। ভাঙলা খাই কি হ'ল? মই পাক খালে। এতিয়া আমি যাবলৈ ওলালো আৰু, হয় নাই? যদি ভিডিঅ'টো চাই ভাল পালে, হয় নাই, কি কৰিব লাগে? লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰি দিব, সাবস্ক্ৰাইব কৰি দিব। Oh my God, thank you, bye.